मातृऋणं। देवव्रतः सुप्रसिद्धः महाराजः। सः कदाचित् स्वमातरं पद्मावतीम् उक्तवान्, अम्ब, पितुः आज्ञानुसारेण अहं राज्यस्य उत्तरदायित्वं निर्वहन् अस्मि। राज्ये सर्वाः प्रजाः सुखसम्पन्नाः सन्ति। अहं गुरुणा प्रदत्तायाः शिक्षायाः सदुपयोगं कृतवान् अस्मि। अतः इदानीम् अहं भूमेः, गुरोः, पितुः, मातुः चरणात् मुक्तः अस्मि इति। पुत्रस्य देवव्रतस्य एतादृशीं वाणीं श्रुत्वा माता पद्मावती हसितवती। उक्तवती च, पुत्र, भवान् सर्वेभ्यः ऋणेभ्यः मुक्तः अस्ति इति तु सत्यमेव, परन्तु मम एका अपेक्षा अस्ति, तां भवान् पूरयतु इति। का सा अपेक्षा इति पृष्टवान् देवव्रतः। भवान् यदा शिशुः आसीत् तदा भवन्तं मम शय्यायां शाययित्वा आनन्दम् अनुभवामि स्म। अद्यापि भवान् मया सह स्वपितुः येन भवतः शैशवं स्मरन्ति, अहं सुखम् अनुभवामि इति उक्तवती महाराज्ञी। देवव्रतः अङ्गीकृतवान्। तस्मिन् दिने रात्रौ सः मातुः शयनागारे एव सुप्तवान्। किञ्चित् कालानन्तरं पद्मावती पुत्रमुक्तवती, वत्स, महती पिपासा बाधते, पानार्थं किञ्चित् जलम् आनयतु इति। देवव्रतः चषकेण जलम् आनीय मातुः हस्ते दातुम् उद्युक्तः। तदा चषकः हस्तात् शय्यायाम् अपतत्। शय्यावस्त्रम् आर्द्रं जातम्। देवव्रतः पुनः जलम् आनीय दत्तवान्। पुनः मातुः हस्तात् चषकः पतितः। एवं द्वित्रिवारं तस्याः हस्तात् चषकः पतितः। सम्पूर्णं शय्यावस्त्रं जलेन आर्द्रम् अभवत्। खिन्नः भूत्वा देवव्रतः उक्तवान्, अम्ब, भवत्याः कारणतः सम्पूर्णं शय्यावस्त्रम् आर्द्रम् अभवत्। अधुना अहम् अत्र निद्रां कर्तुं न शक्नोमि। अहं स्वशय्यायां निद्रां करोमि इति। तदा माता उक्तवती, वत्स, यदा भवान् शिशुः आसीत् तदा पुनः पुनः शय्यावस्त्रम् आर्द्रं करोति स्म। यदा सम्पूर्णं शय्यावस्त्रम् आर्द्रं भवति स्म, तदा अहं भवन्तम् अङ्के शाययित्वा स्वयम् आर्द्रे शय्यावस्त्रे शयनं करोमि स्म इति। मातुः एतद् वचनं श्रुतवतः देवव्रतस्य नेत्रे उद्घाटिते। अहं सर्वस्मात् ऋणात् मुक्तः भवितुं शक्नोमि, किन्तु मातृऋणात् मुक्तः भवितुं न शक्नोमि इति सः ज्ञातवान्। मातुः क्षमां च प्रार्थितवान्। समाप्तः।